ओं श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता जुजुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनम् अब्रवीत् पश्यैतां पाण्डुपुत्राणां आचार्यं महतीं चुमुं व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वसा भीमार्जुन समायुधि जुजुधान विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तीभोजश्च शैवश्च नूरपुङ्गवः युधामनुश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्र द्रौपदयाश्च सर्व एव महारथाः।